इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः ललितमोहनः तिवारी। आदौ मुख्यवार्ताः। प्रवर्तन निदेशालयेन अद्य हरियाणा राज्यस्य एकस्य भूसम्बद्ध धनशोधन प्रकरणस्य अन्वेषणस्य सन्दर्भे रॉबर्ट वाड्रा इत्यनेन साकं परिपृच्छा कृता। WPI इत्यस्याः आधारिता मुद्रास्फीतिः अस्मिन् वर्षे मार्च मासे 2.5% अपचीय सञ्जातम् अस्ति। अमेरिका देशेन वैद्युतिकीय वस्तुषु अस्थायी प्रशुल्क उपशमनस्य अनन्तरं सकारात्मक वैश्विक संकेतानां मध्ये अद्य मानदण्ड देशीय समान सूचकाङ्कः 2% यावत् औन्नत्यम् अवाप्नोत्। भारतीय ऋतुविज्ञान विभागेन भणितं यत् अस्मिन् वर्षे जून मासादारभ्य सितंबर मासं यावत् अधिकवृष्टेः संभावना वर्तते। अपि च 25,2000 वर्षस्य लक्ष्यभेद विश्वचषक स्पर्धायाः द्वितीय चरणम् अद्य पेरू देशस्य लीमा नगरे समारप्स्यते। अथ वार्ताः विस्तरेण। प्रवर्तन निदेशालयेन अद्य हरियाणा राज्यस्य एकस्य भूसम्बद्ध धनशोधन प्रकरणस्य अन्वेषणस्य सन्दर्भे अद्यैव कांग्रेस पक्षस्य वरिष्ठ नेत्रा प्रियंका गांधी वाड्रा इत्यस्याः पतिः रॉबर्ट वाड्रा इत्यनेन साकं परिपृच्छा कृता। प्रकरणमिदं गुरुग्रामे तस्य समवायद्वारा भूक्रयणमालक्ष्य सम्बद्धः अस्ति। रॉबर्ट वाड्रा अद्य परिपृच्छायै राष्ट्रिय राजधान्याः प्रवर्तन निदेशालयस्य कार्यालयं सम्प्राप्तः। WPI इत्यस्याः आधारिता मुद्रास्फीतिः अस्मिन् वर्षे मार्च मासे 2.5% अपचीय सञ्जातम् अस्ति। वाणिज्य उद्योग मन्त्रालयेन अद्य प्रसारिते प्रतिवेदने उक्तं यत् अस्य वर्षस्य फरवरी मासे मुद्रास्फीतिः 2.38% आसीत्। अमेरिका देशेन वैद्युतिकीय वस्तुषु अस्थायी प्रशुल्क उपशमनस्य अनन्तरं सकारात्मक वैश्विक संकेतानां मध्ये अद्य मानदण्ड देशीय समान सूचकाङ्कः 2% यावत् औन्नत्यम् अवाप्नोत्। तथा च वाहन क्षेत्रस्य कृते अतिरिक्त प्रशुल्क मुक्तेः आशाम् अवाप्नोत्। बॉम्बे स्टॉक एक्सचेंज इत्यस्य 30 शेयर सूचकाङ्कः सेंसेक्स इति 870,510 अंकैः औन्नत्येन 35,770,670 परिसमाप्तः। भारतीय ऋतुविज्ञान विभागेन भणितं यत् अस्मिन् वर्षे जून मासादारभ्य सितंबर मासं यावत् अधिकवृष्टेः संभावना वर्तते। नवदिल्ल्यां वार्ताहरान् सम्बोधयन् भारतीय ऋतुविज्ञान विभागस्य महानिदेशकः मृत्युञ्जय महापात्रा प्रोक्तवान् यत् पूर्वोत्तर उत्तर पश्चिम प्रायद्वीपीय भारतस्य केषाञ्चन क्षेत्राणाम् अतिरिच्य देशस्य केषुचित् भागेषु अधिकवृष्टेः संभावना वर्तते, यत्र सामान्यतः अल्पवृष्टेः संभावना वर्तते। पूरी देश में 2025 के दक्षिण पश्चिम मानसून जून से सितंबर तक की ऋतुनिष्ठ वर्षा सामान्य से अधिक यानी 104% से लॉन्ग टर्म एवरेज का होने का संभावना है। न्यूट्रल एलिनो सदर्न ऑसिलेशन कंडीशन, न्यूट्रल इंडियन ओशन डाइपोल, लोअर देन नॉर्मल स्नो कवर एरिया हमारे आने वाले मानसून सीजन के लिए फेवरेबल है और हम इस सीजन में एक एबो नॉर्मल सीजनल रेनफॉल एक्सपेक्ट कर रहे हैं और क्वांटिटेटिवली 105% है। संस्कृत वार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर चल दूरभाषीय तंत्रांशे अपि उपलब्धो भविष्यति। प्रधानमन्त्रिणा नरेन्द्र मोदिना उक्तं यत् सद्यः एव पारितस्य वक्फ संशोधन अधिनियमस्य विषये कांग्रेस दलं मताकर्षणस्य राजनीतिं कुर्वन् अस्ति। सः कांग्रेस पक्षे आरोपयन् उक्तवान् यत् ते सत्तायां स्थातुं संविधानस्य भावनां मर्दयन्ति। अनुसूचित जातयः, अनुसूचित जनजातयः, ओबीसी समुदायं च द्वितीय श्रेण्याः नागरिकरूपेण व्यवहारं करोति। डॉक्टर भीमराव अम्बेडकर वर्यस्य जन्मदिवसस्य अवसरे अनेकाः विकास परियोजनाः समारभ्य ह्यः हरियाणायाः यमुनानगरे सभां सम्बोधयन् प्रधानमन्त्रिणा एतत् उक्तम्। इतने सालों तक चल रहे वक्फ के कानून में आनन फानन संशोधन कर दिया ताकि चुनाव में वोट पा सके। ये कहते हैं कि उन्होंने मुसलमानों के हित में किया। मैं जरा ऐसे सभियों से पूछना चाहता हूं, अगर सच्चे अर्थ से आपके दिल में मुसलमानों के लिए थोड़ी भी हमदर्दी है तो कांग्रेस पार्टी अपने पार्टी के अध्यक्ष मुसलमान को बनाए।
केन्द्रीय अल्पसंख्यक प्रकरणानां मन्त्री किरेन रिजिजू उक्तवान् यत् वक्फ संशोधन अधिनियमः केन्द्र सर्वकारस्य नीतेः भागः अस्ति यः जनानाम् अधिकारस्य रक्षणार्थं तथा च अनेन देशस्य कस्यापि नागरिकस्य भूमिं कोऽपि अवैधरूपेण अतिक्रमणं न कर्तुं शक्नोति। कोच्चिनगरे वार्ताहरान् सम्बोधयन् श्री रिजिजूः अवदत् यत् मुनम्बम इत्यस्य भूमिः एकपक्षीयरूपेण वक्फ भूमिरूपेण घोषयितुं न अनुमन्यते। प्रत्येकस्य नागरिकस्य अधिकाराः रक्षिताः भविष्यन्ति। मन्त्री अग्रे अवदत् यत् विपक्षः जनान् भ्रामयति तथा च वक्फ संशोधन अधिनियमः कमपि समुदायं लक्ष्यं न करोति तथा च अनेके मुस्लिम संस्थाः विधेः समर्थने अग्रे समागताः। Campaign going on to set a narrative that the central government is working against Muslim community. No, we are here to correct the mistakes done in the past and to provide justice to the needy people. Let me also remind that it is not only other communities, not only Christian communities, but crores and crores of Muslim women, the poor Muslims. अद्य आकाशवाण्याः हैदराबाद केन्द्रं हीरक जयन्तीम् आमान्यते। अस्मिन्नेव पूर्वे हैदराबाद राज्ये निजामस्य डेक्कन रेडियो 50-ऊनविंशतितमे वर्षे अस्मिन्नेव दिने भारत प्रशासनस्याधीनं सञ्जातम्। तदनन्तरं केषुचित् दिवसेषु एव आकाशवाण्याः अन्तर्गतं समागतम् आसीत्। आकाशवाण्याः समाचार सेवा प्रभागस्य महानिदेशिका आकाशवाण्याः हैदराबाद केन्द्रस्य परिसरे हीरक जयन्त्याः स्तम्भस्य अन्तर्जालीय पटल माध्यमेन उद्घाटनं विहितवती। अस्मिन् अवसरे सा प्रोक्तवती यत् प्रसारण प्रौद्योगिकीषु परिवर्तनेन अस्याः प्रसारण क्षमता संवर्धिता जाता अस्ति। सममेव सा कथिता यत् आकाशवाण्याः हैदराबाद केन्द्रं 7 भाषासु विविध कार्यक्रमाणां प्रसारणं करोति। अस्मिन् अवसरे आकाशवाण्याः निदेशिका डॉक्टर प्रज्ञा पालिवाल गौड़ः आकाशवाण्याः हैदराबाद केन्द्रस्य कर्मचारिणां कृते शुभकामनाः प्रदत्तवती। विदेशमन्त्री डॉक्टर एस जयशंकरः गुजरातस्य नर्मदा मण्डलमालक्ष्य 11 कोट्यधिक मूल्यानां विविध विकास परियोजनानाम् उद्घाटनं विहितवान्। सः MPLAD इति कार्यक्रमस्यान्तर्गतं लाछरास ग्रामे स्मार्ट आंगनवाड़ी स्मार्ट कक्षा चोभयोः उद्घाटनं कृतवान्। सः राजपीपला नगरे डाक सेवा नियोजन केन्द्रस्यापि यात्रां विहितवान्। श्री जयशंकरः सुचारुतया कुशलतया च नियोजन सेवा प्रदानार्थं डाकगृहस्य जनानां प्रयत्नस्य प्रशंसाम् अकरोत्। सः तत्रत्य छोटू भाई पुरातन क्रीडा परिसरे आधुनिक साधनैः उन्नतं नवीनं जिम्नास्टिक इति क्रीडा भवनमपि उद्घाटितवान्। वार्ताहरैः सह वार्तालापं कुर्वन् डॉक्टर जयशंकरः अवदत् यत् मूलस्तरस्य विकासद्वारा विकसित भारतस्य स्वप्नं पूर्णं भवितुमर्हति। आज स्मार्ट क्लासरूम उसका उद्घाटन हुआ, बच्चों को देखा कैसे उसका प्रयोग करते हैं और मोबाइल का युग है तो सब बच्चे जो हैं मोबाइल से उनके लिए तो इतना आसान है। ये स्मार्ट क्लासरूम आता है वही स्कूल जो है उनके लिए और इंटरेस्टिंग हो जाता है तो बच्चों का उत्साह देख के तो आनंद आता ही है। यहाँ पब्लिक की सुविधा जो है पासपोर्ट के विषय में कम से कम तो बढ़ गई है। कृषि कृषक कल्याण मंत्री शिवराज सिंह चौहान गुरुवासरे ब्राजीलदेशे संजायमाणस्य वृक्ष इत्याख्यस्य 15तमे कृषिमन्त्रिणोपवेशने भागं भजिष्यति। मन्त्रालयेनोक्तं यत् उपवेशनेऽस्मिन् वृक्षदेशानां मध्ये सहयोग नवाचार न्यायसङ्गत व्यापार माध्यमेन समावेशी कृषिं संवर्धयितुं परिचर्चा भविष्यति। 52 दिवसीयायाः आगामी वार्षिक अमरनाथ यात्रायाः पञ्जीकरणं प्रारब्धम् अस्ति। तीर्थयात्रिणः श्री अमरनाथजी श्राइन बोर्ड इत्यस्य अन्तर्जालपटले jksasb.nic.in इत्यत्र आभासीय इति ऑनलाइन माध्यमेन पञ्जीकरणं कर्तुं शक्नुवन्ति। देशे 40,500 अधिकृत बैंक शाखासु तथा पंचायत भवन वैष्णवी धाम महाजनसभा इत्यादिषु निर्दिष्ट केन्द्रेषु अपि पञ्जीकरणं कर्तुं शक्यते। सर्वेषां तीर्थयात्रिणां कृते पञ्जीकरणम् अनिवार्यं भवति तथा च उच्चक्षेत्रेषु पदयात्रायै स्वास्थ्ययोग्यतायाः पुष्ट्यर्थम् अधिकृत चिकित्सा संस्थायाः निर्गतम् अनिवार्य स्वास्थ्य प्रमाणपत्रम् आवश्यकम् अस्ति। श्रद्धालूनां संख्यां नियन्त्रयितुं प्रतिदिनं प्रायः 15,000 यावत् यात्रिणः एव अनुमताः भविष्यन्ति। 25,200 लक्ष्यभेद विश्वचषक स्पर्धायाः द्वितीयचरणम् अद्य पेरू देशस्य लीमा नगरे समारप्स्यते। स्पर्धायाः प्रसारणं भारतीय समयानुसारं रात्रौ 10:15 भविष्यति। इति वार्ताः।